श्रीमच्छङ्करभगवत्पादविरचितं श्रीमद्भगवद्गीताभाष्यम् अथ पंचमोऽध्यायः। कर्मण्यकर्म यः पश्येत् इति आरभ्य स युक्तः कृत्स्नकर्मकृत् ज्ञानाग्निदग्धकर्माणं शारीरं केवलं कर्म कुर्वन् यदृच्छालाभसन्तुष्टः ब्रह्मार्पणं ब्रह्महविः कर्मजान् विद्धितान् सर्वान् सर्वं कर्माखिलं पार्थ ज्ञानाग्निः सर्वकर्माणि योगसन्न्यस्तकर्माणम् इत्येतैः वचनैः सर्वकर्मसन्न्यासम् अवोचत् भगवान्। छित्त्वैनं संशयं योगम् आतिष्ठ इति अनेन वचनेन योगञ्च कर्मानुष्ठानलक्षणम् अनुतिष्ठ इति उक्तवान्। तयोः उभयोश्च कर्म अनुष्ठान कर्मसन्न्यासनयोः स्थितिगतिवत् परस्पर विरोधात् एकेन सह कर्तुम् अशक्यत्वात् यः पश्येत् इति आरभ्य स युक्तः कृत्स्नकर्म कालभेदेन च अनुष्ठान विधान अभावात् अर्थात् एतयोः अन्यतर कर्तव्यता प्राप्तौ सत्यां यत् प्रशस्यतरम् एतयोः कर्मानुष्ठान कर्मसन्न्यासयोः तत् कर्तव्यं न इतरत् इत्येवं मन्यमानः प्रशस्यतर बुभुत्सया अर्जुन उवाच। सन्न्यासं कर्मणां कृष्ण इत्यादिना। ननु च आत्मविदः ज्ञानयोगेन निष्ठां प्रतिपिपादयिषन् पूर्वोदारुतैः वचनैः भगवान् सर्वकर्मसन्न्यासम् अवोचत् न तु अनात्मज्ञस्य। अतश्च कर्मानुष्ठान कर्मसन्न्यासयोः भिन्नपुरुषविषयत्वात् अन्यतरस्य प्रशस्यतरत्वबुभुत्सया अयं प्रश्नः अनुपपन्नः। सत्यमेव त्वदभिप्रायेण प्रश्नो न उपपद्यते। प्रष्टुः स्वाभिप्रायेण पुनः प्रश्नः युज्यत एव इति वदामः। कथं पूर्व उदारुतैः वचनैः भगवता कर्मसन्न्यासस्य कर्तव्यतया विवक्षितत्वात् प्राधान्यम् अन्तरेण च कर्तारं तस्य कर्तव्यत्वासम्भवात् अनात्मविद् अपि कर्ता पक्षे प्राप्तः अनूद्यत एव। न पुनः आत्मवित् कर्तृत्वकत्वम् एव सन्न्यासस्य विवक्षितम्। इत्येवं मन्वात्मस्य अर्जुनस्य कर्म अनुष्ठान कर्म सन्न्यासयोः अविद्वत् पुरुषकर्तृत्वम् अपि अस्ति इति पूर्वोक्तेन प्रकारेण तयोः परस्पर विरोधात् अन्यतरस्य कर्तव्यत्वे प्राप्ते प्रशस्यतरं च कर्तव्यं न इतरत् इति प्रशस्यतर विविदिशया प्रश्नः न अनुपपन्नः। प्रतिवचनवाक्यार्थनिरूपणेन अपि प्रष्टुः अभिप्रायः एवम् एव इति गम्यते। कथं सन्न्यासकर्मयोगौ निःश्रेयसकरौ तयोस्तु कर्मयोगो विशिष्यते इति प्रतिवचनम्। एतत् निरूप्यम् किम् अनेन आत्मवित् कर्तृकयोः सन्न्यासकर्मयोगयोः निःश्रेयसकरत्वं प्रयोजनम् उक्त्वा तयोः एव कुतश्चित् विशेषात् कर्मसन्न्यासात् कर्मयोगस्य विशिष्टत्वम् उच्यते। आहोस्वित् अनात्मवित् कर्तृकयोः सन्न्यासकर्मयोगयोः तद् उभयम् उच्यते इति। किञ्च अतः यदि आत्मवित् कर्तृकयोः कर्मसन्न्यासकर्मयोगयोः निःश्रेयसकरत्वं तयोस्तु कर्मसन्न्यासात् कर्मयोगस्य विशिष्टत्वम् उच्यते। यदि वा अनात्मवित् कर्तृकयोः सन्न्यासकर्मयोगयोः तद् उभयम् उच्यते इति। अत्र उच्यते आत्मवित् कर्तृकयोः सन्न्यासकर्मयोगयोः असम्भवात् तयोः
निःश्रेयसकरत्ववचनं तदीयाच्च कर्मसन्न्यासात् कर्मयोगस्य विशिष्टत्व अभिधानम् इति एतत् उभयम् अनुपपन्नम्। यदि अनात्मविदः कर्मसन्न्यासः तत्प्रतिकूलश्च कर्मानुष्ठानलक्षणः कर्मयोगः सम्भवेताम् तदा तयोः निःश्रेयसकरत्वोक्तिः कर्मयोगस्य च कर्मसन्न्यासात् विशिष्टत्व अभिधानम् इत्येतत् उभयम् उपपद्येत। आत्मविदः तु सन्न्यासकर्मयोगयोः असम्भवात् तयोः निःश्रेयसकरत्वाभिधानम् कर्मसन्न्यासाच्च कर्मयोगः विशिष्यते इति च अनुपपन्नम्। अत्र आह किम् आत्मविदः सन्न्यासकर्मयोगयोः उभयोरपि असम्भवः आहोस्वित् अन्यतरस्य असम्भवः। यदा च अन्यतरस्य असम्भवः तदा किम् कर्मसन्न्यासस्य उत कर्मयोगस्य इति असम्भवे कारणं च वक्तव्यम् इति। अत्र उच्यते आत्मविदः निवृत्तमिथ्याज्ञानत्वात् विपर्ययज्ञानमूलस्य कर्मयोगस्य असम्भवः स्यात्। जन्मादि सर्वविक्रियारहितत्वेन निष्क्रियम् आत्मानम् आत्मत्वेन यो वेत्ति तस्य आत्मविदः सम्यक् दर्शनेन अपास्त मिथ्याज्ञानस्य निष्क्रियात्म स्वरूप अवस्थानलक्षणं सर्वकर्मसन्न्यासम् उक्त्वा तद्विपरीतस्य मिथ्याज्ञानमूलकर्तृत्व अभिमानपुरस्सरस्य सक्रियात्म स्वरूप अवस्थानरूपस्य कर्मयोगस्य इह गीताशास्त्रे तत्र तत्र आत्मस्वरूप निरूपण प्रदेशेषु सम्यक् ज्ञान मिथ्याज्ञान तत्कार्य विरोधात् अभावः प्रतिपाद्यते। तस्मात् आत्मविदः निवृत्तमिथ्याज्ञानस्य विपर्ययज्ञानमूलः कर्मयोगो न सम्भवति इति उक्तं स्यात्। केषु केषु पुनः आत्मस्वरूपनिरूपणप्रदेशेषु आत्मविदः कर्माभावः प्रतिपाद्यते इति अत्र उच्यते। अविनाशितु तत् इति प्रकृत्य य एनं वेत्ति हन्तारं वेदाविनाशनं नित्यम् इत्यादौ तत्र तत्र आत्मविदः कर्माभावः उच्यते। ननु च कर्मयोगः अपि आत्मस्वरूपनिरूपणप्रदेशेषु तत्र तत्र प्रतिपाद्यते एव। तद्यथा तस्माद्युध्यस्व भारत स्वधर्मम् अपि चावेक्ष्य कर्मण्येवाधिकारस्ते इत्यादौ। अतश्च कथम् आत्मविदः कर्मयोगस्य असम्भवः स्यात् इति अत्र उच्यते। सम्यग्ज्ञान मिथ्याज्ञान तत्कार्यविरोधात् ज्ञानयोगेन सांख्यानाम् इत्यनेन सांख्यानाम् आत्मतत्त्वविदाम् अनात्मवित् कर्मयोगनिष्ठातः निष्क्रियात्मस्वरूपावस्थानलक्षणायाः ज्ञानयोगनिष्ठायाः पृथक्करणात् कृतकृत्यत्वेन आत्मविदः प्रयोजन अन्तराभावात् तस्य कार्यं न विद्यते इति कर्तव्य अन्तराभाववचनाच्च न कर्मणाम् अनारम्भात् सन्न्यासस्तु महाबाहो दुःखम् आप्तुम् अयोगतः इत्यादिना च आत्मज्ञान अंगत्वेन कर्मयोगस्य विधानात् योगारूढस्य तस्यैव शमः कारणम् उच्यते इति अनेन च उत्पन्न सम्यग्दर्शनस्य कर्मयोग अभाववचनात् शारीरं केवलं कर्म कुर्वन् आप्नोति किल्बिषम् इति च शरीरस्थितिकारण अतिरिक्तस्य कर्मणो निवारणात् नैव किञ्चित् करोमि इति युक्तो मन्येत तत्त्ववित् इति अनेन च शरीरस्थितिमात्रप्रयुक्तेषु अपि
दर्शनश्रवणादिकर्मसु आत्मयाथात्म्यविदः करोमि इति प्रत्ययस्य समाहितचेतस्य चेतः तया सदा अकर्तव्यत्व उपदेशात् आत्मतत्त्वविदः सम्यग्दर्शन विरुद्धो मिथ्याज्ञानहेतुकः कर्मयोगः स्वप्ने अपि न संभवितुं शक्यते तस्मात् अनात्मवित् कर्तृकयोरेव संन्यासकर्मयोगयोः निःश्रेयसकरत्ववचनं तदीयाच्च कर्मसन्न्यासात् पूर्वोक्तात्मवित् कर्तृक सर्वकर्मसन्न्यासविलक्षणात् सत्येव कर्तृत्वविज्ञाने कर्मैकदेशविषयात् यमनियमादिसहितत्वेन च दुरनुष्ठेयात् सुकरत्वेन च कर्मयोगस्य विशिष्टत्व अभिधानम् इति एवं प्रतिवचनवाक्यार्थ निरूपणेन अपि पूर्वोक्तः प्रष्टुः अभिप्रायः निश्चीयते इति स्थितम्। जायसी चेत् कर्मणः ते इति अत्र ज्ञानकर्मणोः सह असंभवे यच्छ्रेयः एतयोः तद्ब्रूहि इति एवं पृष्टः अर्जुनेन भगवान् सांख्यानां सन्न्यासिनां ज्ञानयोगेन निष्ठा पुनः कर्मयोगेन योगिनां निष्ठा प्रोक्ते निर्णयं चकार। न च सन्न्यसनात् एव केवलात् सिद्धिं समधिगच्छति इति वचनात् ज्ञानसहितस्य सिद्धिसाधनत्वम् इष्टम् कर्मयोगस्य च विधानात् ज्ञानरहितस्य सन्न्यासः श्रेयान् किं वा कर्मयोगः श्रेयान् इति एतयोः विशेषबुभुत्सया। अर्जुन उवाच सन्न्यासं कर्मणां कृष्ण पुनर्योगं च संशसि यच्छ्रेय एतयोरेकं तन्मे ब्रूहि सुनिश्चितम्। सन्न्यासं परित्यागं कर्मणां शास्त्रीयाणाम् अनुष्ठेय विशेषाणां शंससि प्रशंससि कथयसि इत्येतत्। पुनः योगञ्च तेषामेव अनुष्ठानम् अवश्य कर्तव्यं शंससि। अतः मे कतरत् श्रेयः इति संशयः। किं कर्मानुष्ठानं श्रेयः किं वा तद्धानम् इति। प्रशस्यतरं च अनुष्ठेयम्। अतश्च यत् श्रेयः प्रशस्यतरम् एतयोः कर्मसन्न्यासकर्मयोगयोः यत् अनुष्ठानात् श्रेयो वाप्तिः मम स्यात् इति मन्यसे तत् एकम् अन्यतरत् सह एकपुरुष अनुष्ठेयत्वासंभवात् मे ब्रूहि सुनिश्चितम् अभिप्रेतं तवेति। स्वाभिप्रायम् आचक्षाणो निर्णयाय श्रीभगवानुवाच सन्न्यासः कर्मयोगश्च निःश्रेयसकरावुभौ तयोस्तु कर्मसन्न्यासात् कर्मयोगो विशिष्यते। सन्न्यासः कर्मणां परित्यागः कर्मयोगश्च तेषाम् अनुष्ठानं तौ उभौ अपि निःश्रेयसकरौ मोक्षं कुर्वाते ज्ञानोत्पत्ति हेतुत्वेन। उभौ यद्यपि निःश्रेयसकरौ तथापि तयोस्तु निःश्रेयसहेत्वोः कर्मसन्न्यासात् केवलात् कर्मयोगो विशिष्यते इति कर्मयोगं स्तौति। कस्मात् इति आह ज्ञेयः स नित्यसन्न्यासी यो न द्वेष्टि न काङ्क्षति निर्द्वन्द्वो हि महाबाहो सुखं बन्धात् प्रमुच्यते। ज्ञेयः ज्ञातव्यः स कर्मयोगी नित्यसन्न्यासी इति यो न द्वेष्टि किंचित् न काङ्क्षति दुःखसुखे तत्साधने च। एवं विधो यः कर्मणि वर्तमानः अपि स नित्यसन्न्यासी इति ज्ञातव्यः इत्यर्थः। निर्द्वन्द्वः द्वन्द्ववर्जितः हि यस्मात् महाबाहो सुखं बन्धात् अनायासेन प्रमुच्यते। सन्न्यास कर्मयोगयोः भिन्न पुरुष अनुष्ठेययोः
विरुद्धयोः फले अपि विरोधः युक्तः न तु उभयोः निःश्रेयसकरत्वम् एव इति प्राप्ते इदम् उच्यते। सांख्ययोगौ पृथक् बालाः प्रवदन्ति न पंडिताः एकमप्यास्थितः सम्यक् उभयोर्विन्दते फलम्। सांख्ययोगौ पृथक् विरुद्धफलफलौ भिन्नफलौ बालाः प्रवदन्ति न पंडिताः। पंडिताः तु ज्ञानिन एकं फलम् अविरुद्धम् इच्छन्ति। कथम्? एकम् अपि सांख्ययोगयोः सम्यक् आस्थितः सम्यक् अनुष्ठितवान् इत्यर्थः। उभयोः विन्दते फलम्। उभयोः तदेव हि निःश्रेयसं फलम्। अतः न फले विरोधः अस्ति। ननु संन्यासकर्मयोगशब्देन प्रस्तुत्य सांख्ययोगयोः फल एकत्वं कथम् इह अप्रकृतं ब्रवीति? न एष दोषः। यद्यपि अर्जुनेन संन्यासं कर्मयोगं च केवलम् अभिप्रेत्य प्रश्नः कृतः, भगवान् तु तत् अपरित्यागेन एव स्वाभिप्रेतं च विशेषं संयोज्य शब्दान्तरवाच्यतया प्रतिवचनं ददौ सांख्ययोगौ इति। तौ एव संन्यासकर्मयोगौ ज्ञान तदुपाय समबुद्धित्वादि संयुक्तौ सांख्ययोग शब्दवाच्यौ इति भगवतो मतम्। अतः न अप्रकृत प्रक्रियेति। एकस्यापि सम्यक् अनुष्ठानात् कथम् उभयोः फलं विन्दते इति उच्यते। यत् सांख्यैः प्राप्यते स्थानं तद्योगैरपि गम्यते। एकं सांख्यं च योगं च यः पश्यति स पश्यति। यत् सांख्यैः ज्ञाननिष्ठैः सन्न्यासिभिः प्राप्यते स्थानं मोक्षाख्यं तत् योगैरपि ज्ञानप्राप्त्युपायत्वेन ईश्वरे समर्प्य कर्माणि आत्मनः फलम् अनभिसन्धाय अनुतिष्ठन्ति ये ते योगाः योगिनः तैः अपि परमार्थज्ञान संन्यासप्राप्तिद्वारेण गम्यते इति अभिप्रायः। अतः एकं सांख्यं च योगं च यः पश्यति फल एकत्वात् स पश्यति सम्यक् पश्यति इति अर्थः। एवं तर्हि योगात् संन्यास एव विशिष्यते। कथं तर्हि इदम् उक्तं? तयोस्तु कर्मसन्न्यासात् कर्मयोगो विशिष्यते इति। शृणु तत्र कारणम्। त्वया पृष्टं केवलं कर्मसन्न्यासं कर्मयोगं च अभिप्रेत्य तयोः अन्यतरः कः श्रेयान् इति। तद् अनुरूपं प्रतिवचनं मया उक्तं। कर्मसन्न्यासात् कर्मयोगः विशिष्यते इति ज्ञानम् अनपेक्ष्य। ज्ञानापेक्षस्तु सन्न्यासः सांख्यम् इति मया अभिप्रेतः। परमार्थयोगश्च स एव। यस्तु कर्मयोगः वैदिकः स च तादर्थ्यात् योगः सन्न्यास इति च उपचर्यते। कथं तादर्थ्यम् इति उच्यते। सन्न्यासस्तु महाबाहो दुःखम् आप्तुम् अयोगतः योगयुक्तो मुनिर्ब्रह्म न चिरेणाधिगच्छति। सन्न्यासः तु पारमार्थिकः हे महाबाहो दुःखम् आप्तुं प्राप्तुम् अयोगतः योगेन विना। योगयुक्तः वैदिकेन कर्मयोगेन ईश्वर समर्पित रूपेण फलनिरपेक्षेण युक्तः मुनिः मननात् ईश्वर स्वरूपस्य मुनिः ब्रह्म परमात्मज्ञाननिष्ठालक्षणत्वात् प्रकृतः सन्न्यासः ब्रह्म उच्यते। न्यास इति ब्रह्मा ब्रह्मा हि परः इति श्रुतेः। ब्रह्म परमार्थसन्न्यासं परमार्थज्ञाननिष्ठालक्षणं न चिरेण क्षिप्रम् एव अधिगच्छति प्राप्नोति। अतः मया उक्तं कर्मयोगो विशिष्यते इति। यदा पुनः अयं सम्यग्ज्ञानप्राप्ति
उपायत्वेन योगयुक्तो विशुद्धात्मा विजितात्मा जितेन्द्रियः सर्वभूतात्मभूतात्मा कुर्वन्नपि न लिप्यते। योगेन युक्तः योगयुक्तः विशुद्धात्मा विशुद्धसत्त्वः विजितात्मा विजितदेहः जितेन्द्रियश्च सर्वभूतात्मभूतात्मा सर्वेषां ब्रह्मादीनां स्तम्भपर्यन्तानां भूतानाम् आत्मभूतः आत्मा प्रत्यक्चेतनो यस्य सः सर्वभूतात्मभूतात्मा सम्यग्दर्शी इति अर्थः। स तत्र एवं वर्तमानः लोकसंग्रहाय कर्म कुर्वन्नपि न लिप्यते न कर्मभिः बध्यते इत्यर्थः। न च असौ परमार्थतः करोति इति अतः नैव किञ्चित् करोमीति युक्तो मन्येत तत्त्ववित् पश्यन् शृण्वन् स्पृशन् जिघ्रन् अश्नन् गन्धन् स्वपन् श्वसन् प्रलपन् विसृजन् गृह्णन् उन्मिषन् निमिषन्नपि इन्द्रियाणीन्द्रियार्थेषु वर्तन्त इति धारयन्। नैव किञ्चित् करोमि इति युक्तः समाहितः सन् मन्येत चिन्तयेत्। तत्त्ववित् आत्मनो याथात्म्यं तत्त्वं वेत्ति इति तत्त्ववित् परमार्थदर्शी इति अर्थः। कदा कथं वा तत्त्वम् अवधारयन् मन्येत इति उच्यते। पश्यन् इति मन्येत इति पूर्वेण सम्बन्धः। यस्य एवं तत्त्वविदः सर्वकार्यकरणचेष्टासु कर्मसु अकर्मैव पश्यतः सम्यग्दर्शिनः तस्य सर्वकर्मसन्न्यासे एव अधिकारः कर्मणः अभावदर्शनात्। न हि मृगतृष्णिकायाम् उदकबुद्ध्या पानाय प्रवृत्तः उदक अभावज्ञाने अपि तत्र एव पानप्रयोजनाय प्रवर्तते। यस्तु पुनः अतत्त्ववित् प्रवृत्तश्च कर्मयोगे ब्रह्मण्यादाय कर्माणि संगं त्यक्त्वा करोति यः लिप्यते न स पापेन पद्मपत्रम् इवाम्भसा। ब्रह्मणि ईश्वरे आधाय निक्षिप्य तदर्थं कर्म करोमि इति भृत्य इव स्वाम्यर्थं सर्वाणि कर्माणि मोक्षे अपि फले संगं त्यक्त्वा करोति यः सर्वकर्माणि लिप्यते न स पापेन न सम्बध्यते पद्मपत्रम् इव अम्भसा उदकेन। केवलं सत्त्वशुद्धिमात्रम् एव फलं तस्य कर्मणः स्यात्। यस्मात् कायेन मनसा बुद्ध्या केवलैरिन्द्रियैरपि योगिनः कर्म कुर्वन्ति संगं त्यक्त्वात्मशुद्धये। कायेन देहेन मनसा बुद्ध्या च केवलैः ममत्ववर्जितैः ईश्वराय एव कर्म करोमि न मम फलाय इति ममत्वबुद्धिशून्यैः इन्द्रियैः अपि केवलशब्दः कायादिभिः अपि प्रत्येकं सम्बध्यते सर्वव्यापारेषु ममतावर्जनाय। योगिनः कर्मिणः कर्म कुर्वन्ति संगं त्यक्त्वा फलविषयम् आत्मशुद्धये सत्त्वशुद्धये इत्यर्थः। तस्मात् तत्रैव तव अधिकारः इति कुरु कर्म एव। यस्माच्च युक्तः कर्मफलं त्यक्त्वा शान्तिम् आप्नोति नैष्ठिकीम् अयुक्तः कामकारेण फले सक्तो निबध्यते। युक्तः ईश्वराय कर्माणि करोमि न मम फलाय इति एवं समाहितः सन् कर्मफलं त्यक्त्वा परित्यज्य शान्तिं मोक्षाख्याम् आप्नोति नैष्ठिकीं निष्ठायां भवाम् सत्त्वशुद्धिज्ञानप्राप्ति सर्वकर्मसन्न्यासज्ञाननिष्ठाक्रमेण इति वाक्यशेषः। यस्तु पुनः अयुक्तः असमाहितः कामकारेण करणं कारः कामस्य कारः कामकारः तेन कामकारेण
काम प्रेरित तया इति अर्थः। मम फलाय इदं करोमि कर्म इत्येवं फले सक्तः निबध्यते। अतः त्वं युक्तः भव इति अर्थः। यस्तु परमार्थदर्शी सः। सर्वकर्माणि मनसा सन्न्यस्यास्ते सुखं वशी नवद्वारे पुरे देहि नैव कुर्वन्न कारयन्। सर्वाणि कर्माणि सर्वकर्माणि सन्न्यस्य परित्यज्य नित्यं नैमित्तिकं काम्यं प्रतिषिद्धं च तानि सर्वाणि कर्माणि मनसा विवेकबुद्ध्या कर्मादौ अकर्मसन्दर्शनेन सन्त्यज्य इति अर्थः। आस्ते तिष्ठति सुखम्। त्यक्त वाङ्मनः कायचेष्टः निरायासः प्रसन्नचित्तः आत्मनः अन्यत्र निवृत्त सर्वबाह्य प्रयोजनः इति सुखम् आस्ते इति उच्यते। वशी जितेन्द्रिय इत्यर्थः। क्व कथम् आस्ते इति आह नवद्वारे पुरे। सप्त शीर्षण्यानि आत्मन उपलब्धिद्वाराणि अवाक् द्वे मूत्रपुरीश विसर्गार्थे तैः द्वारैः नवद्वारं पुरम् उच्यते शरीरम्। पुरम् इव पुरम् आत्मैकस्वामिकम् तद् अर्थप्रयोजनैश्च इन्द्रियमनोबुद्धिविषयैः अनेकफलविज्ञानस्य उत्पादकैः पौरैरिव अधिष्ठितम्। तस्मिन् नवद्वारे पुरे देहि सर्वं कर्म सन्न्यस्य आस्ते। किं विशेषणेन? सर्वो हि देही सन्न्यासी असन्न्यासी वा देहे एव आस्ते। तत्र अनर्थकं विशेषणम् इति उच्यते। यस्तु अज्ञः देही देहेन्द्रियसङ्घातमात्रात्मदर्शी स सर्वः अपि गेहे भूमौ आसने वा आसे इति मन्यते। न हि देहमात्रात्मदर्शिनः गेहे इव देहे आसे इति प्रत्ययः सम्भवति। देहादि संघात व्यतिरिक्तात्मदर्शिनः तु देहे आसे इति प्रत्ययः उपपद्यते। परकर्मणां च परस्मिन् आत्मनि अविद्यया अध्यारोपितानां विद्यया विवेकज्ञानेन मनसा सन्न्यास उपपद्यते। उत्पन्न विवेकज्ञानस्य सर्वकर्मसन्न्यासिनः अपि गेहे इव देहे एव नवद्वारे पुरे आसनं प्रारब्धफलकर्मसंस्कारशेष अनुवृत्त्या देह एव विशेषविज्ञान उत्पत्तेः। देहे एव आस्ते इति अस्ति एव विशेषणफलं विद्वद् अविद्वत् प्रत्ययभेदापेक्षत्वात्। यद्यपि कार्यकरणकर्माणि अविद्यया आत्मनि अध्यारोपितानि सन्न्यस्य आस्ते इत्युक्तम्, तथापि आत्मसमवायितु कर्तृत्वं कार्यतृत्वं च स्यात् इति आशंक्य आह नैव कुर्वन् स्वयं न च कार्यकरणानि कारयन् क्रियासु प्रवर्तयन्। किं यत् तत् कर्तृत्वं कार्यतृत्वं च देहिनः स्वात्मसमवायी सत् सन्न्यासात् न संभवति। यथा गच्छतो गतिः गमनव्यापार परित्यागे न स्यात् तद्वत् किं वा स्वत एव आत्मनः न अस्ति इति अत्र उच्यते। न अस्ति आत्मनः स्वतः कर्तृत्वं कारयितृत्वं च। उक्तं हि अविकार्यः अयम् उच्यते। शरीरस्थः अपि न करोति न लिप्यते इति। ध्यायति इव लेलायति इव इति श्रुतेः। किंच न कर्तृत्वं न कर्माणि लोकस्य सृजति प्रभुः न कर्मफल संयोगं स्वभावस्तु प्रवर्तते। न कर्तृत्वं स्वतः कुरु इति न अपि कर्माणि रथ घट प्रासादादीनि ईप्सिततमानि लोकस्य सृजति उत्पादयति प्रभुः आत्मा। न अपि रथादि कृतवतः तत्फलेन संयोगं न कर्मफल संयोगम्। यदि किंचित् अपि स्वतः न करोति न कारयति च देही
कः तर्हि कुर्वन् कारयंश्च प्रवर्तते इति उच्यते। स्वभावस्तु स्वभावः स्वभावः अविद्यालक्षणा प्रकृतिः माया प्रवर्तते दैवी इत्यादिना वक्ष्यमाणा। परमार्थतः ततः तु नादत्ते कस्यचित् पापं न चैव सुकृतं विभुः अज्ञानेनावृतं ज्ञानं तेन मुह्यन्ति जन्तवः। न आदत्ते न च गृह्णाति भक्तस्य अपि कस्यचित् पापं न चैव आदत्ते सुकृतं भक्तैः प्रयुक्तं विभुः। किमर्थं तर्हि भक्तैः पूजादिलक्षणं यागदान होमादिकं च सुकृतं प्रयुज्यते इति आह। अज्ञानेन आवृतं ज्ञानं विवेकविज्ञानं तेन मुह्यन्ति करोमि कारयामि भोक्ष्ये भोजयामि इति एवं मोहं गच्छन्ति अविवेकिनः संसारिणः जन्तवः। ज्ञानेन तु तदज्ञानं येषां नाशितम् आत्मनः तेषाम् आदित्यवज्ञानं प्रकाशयति तत्परम्। ज्ञानेन तु येन अज्ञानेन आवृताः मुह्यन्ति जन्तवः तत् अज्ञानं येषां जन्तूनां विवेकज्ञानेन आत्मविषयेण नाशितम् आत्मनः भवति तेषां जन्तूनाम् आदित्यवत् यथा आदित्यः समस्तं रूपजातम् अवभासयति तद्वत् ज्ञानं ज्ञेयं वस्तु सर्वं प्रकाशयति तत् परं परमार्थतत्त्वम्। यत् परं ज्ञानं प्रकाशितं तद्बुद्धयस्तदात्मानः तन्निष्ठास्तत्परायणाः गच्छन्त्य पुनरावृत्तिं ज्ञाननिर्धूतकल्मषाः। तस्मिन् ब्रह्मणि गता बुद्धिः येषां ते तद्बुद्धयः तदात्मानः तदेवं परं ब्रह्म आत्मा येषां ते तदात्मानः। तन्निष्ठाः निष्ठा अभिनिवेशः तात्पर्यं सर्वाणि कर्माणि सन्न्यस्य तस्मिन् ब्रह्मणि एव अवस्थानं येषां ते तन्निष्ठाः। तत्परायणाः च तदेव परम् अयनं परागतिः येषां भवति ते तत्परायणाः केवल आत्मरतय इत्यर्थः। येषां ज्ञानेन नाशितम् आत्मनः अज्ञानं ते गच्छन्ति एवं विधाः अपुनरावृत्तिम् अपुनर्देहसम्बन्धं ज्ञाननिर्धूतकल्मषाः। यथोक्तेन ज्ञानेन निर्धूतः नाशितः कल्मषः पापादिसंसारकारणदोषः येषां ते ज्ञाननिर्धूतकल्मषाः यतयः इति अर्थः। येषां ज्ञानेन नाशितम् आत्मनः अज्ञानं ते पंडिताः कथं तत्त्वं पश्यन्ति इति उच्यते। विद्या विनय संपन्ने ब्राह्मणे गविहस्तिनि शुनि चैव श्वपाके च पंडिताः समदर्शिनः। विद्या विनय संपन्ने विद्या च विनयश्च विद्या विनयौ विनयः उपशमः ताभ्यां विद्या विनयाभ्यां संपन्नः विद्या विनय संपन्नः विद्वान् विनीतः च यो ब्राह्मणः तस्मिन् ब्राह्मणे गवि हस्तिनि शुनि च एव श्वपाके च पंडिताः समदर्शिनः। विद्या विनय संपन्ने उत्तम संस्कारवती ब्राह्मणे सात्विके मध्यमायां च राजस्यां गवी संस्कारहीनायाम् अत्यन्तम् एव केवल तामसे हस्त्यादौ च सत्वादिगुणैः तज्जैश्च संस्कारैः तथा राजसैः तथा तामसैश्च संस्कारैः अत्यन्तम् एव अस्पृष्टं समम् एकम् अविक्रियम् तत्ब्रह्म द्रष्टुं शीलं येषां ते पंडिताः समदर्शिनः। ननु अभोज्यान्नाः ते दोषवन्तः समासमाभ्यां विषमसमे पूजातः इति स्मृतेः। न ते दोषवन्तः कथम् इहैव तैर्यतः सर्गो येषां साम्ये स्थितं मनः
निर्दोषं हि समं ब्रह्म तस्माद् ब्रह्मणि ते स्थिताः। इह एव जीवद्भिः एव तैः समदर्शिभिः पंडितैः जितः वशीकृतः सर्गः जन्म येषां साम्ये सर्वभूतेषु ब्रह्मणि समभावे स्थितं निश्चलीभूतं मनः अंतःकरणम्। निर्दोषं यद्यपि दोषवत्सु श्वपाकादिषु मूढैः तद्दोषैः दोषवत् इव विभाव्यते, तथापि तद्दोषैः अस्पृष्टम् इति निर्दोषं दोषवर्जितं हि यस्मात् नापि स्वगुणभेदभिन्नं निर्गुणत्वात् चैतन्यस्य। वक्ष्यति च भगवान् इच्छादीनां क्षेत्रधर्मत्वम् अनादित्वान् निर्गुणत्वात् इति च। नापि अन्त्या विशेषाः आत्मनो भेदकाः सन्ति प्रतिशरीरं तेषां सत्त्वे प्रमाणानुपपत्तेः। अतः समं ब्रह्म एकञ्च तस्मात् ब्रह्मणि एव ते स्थिताः। तस्मात् न दोषगन्धमात्रम् अपि तान् स्पृशति। देहादिसङ्गात् आत्मदर्शनाभिमानाभावात् तेषाम्। देहादिसङ्गात् आत्मदर्शनाभिमानवत् विषयं तु तत्सूत्रं समासमाभ्यां विषमसमे पूजातः इति पूजा विषयत्वेन विशेषणात्। दृश्यते हि ब्रह्मवित् षडङ्गवित् चतुर्वेदवित् इति पूजादानादौ गुणविशेषसम्बन्धः कारणम्। ब्रह्म तु सर्वगुणदोषसम्बन्धवर्जितम् इति अतः ब्रह्मणि ते स्थिताः इति युक्तम्। कर्मविषयं च समासमाभ्याम् इत्यादि। इदं तु सर्वकर्मसन्न्यासविषयं प्रस्तुतं सर्वकर्माणि मनसा इति आरभ्य अध्याय परिसमाप्तेः। यस्मात् निर्दोषं समं ब्रह्म आत्मा तस्मात् न प्ररुष्येत् प्रियं प्राप्य नोद्विजेत् प्राप्य च प्रियं स्थिरबुद्धिरसम्मूढो ब्रह्मविद् ब्रह्मणि स्थितः। न प्ररुष्येत् प्रहर्षं न कुर्यात् प्रियम् इष्टं प्राप्य लब्ध्वा। न उद्विजेत् प्राप्य च अप्रियम् अनिष्टं लब्ध्वा। देहमात्र आत्मदर्शिनां हि प्रिया प्रिय प्राप्ति हर्ष विषादौ कुर्वाते न केवलात्मदर्शिनः तस्य प्रिया प्रिय प्राप्ति असंभवात्। किंच सर्वभूतेषु एकः समः निर्दोषः आत्मा इति स्थिरा निर्विचिकित्सा बुद्धिः यस्य सः स्थिरबुद्धिः असम्मूढ़ः सम्मोहवर्जितः च स्यात्। यथा उक्त ब्रह्मवित् ब्रह्मणि स्थितः अकर्मकृत् सर्वकर्मसन्न्यासी इति अर्थः। किंच ब्रह्मणि स्थितः बाह्यस्पर्शेष्वसक्तात्मा विन्द्यत्यात्मनि यत्सुखं स ब्रह्मयोगयुक्तात्मा सुखम् अक्षयमश्नुते। बाह्यस्पर्शेषु बाह्याश्च ते स्पर्शाः च बाह्यस्पर्शाः स्पृश्यन्ते इति स्पर्शाः शब्दादयो विषयाः तेषु बाह्यस्पर्शेषु असक्तः आत्मा अंतःकरणं यस्य सः अयम् असक्तात्मा विषयेषु प्रीतिवर्जितः सन् विन्दति लभते आत्मनि यत् सुखं तत् विन्दति इति एतत्। स ब्रह्मयोगयुक्तात्मा ब्रह्मणि योगः समाधिः ब्रह्मयोगः तेन ब्रह्मयोगेन युक्तः समाहितः तस्मिन् व्यापृतः आत्मा अंतःकरणं यस्य सः ब्रह्मयोगयुक्तात्मा सुखम् अक्षयम् अश्नुते व्याप्नोति। तस्मात् बाह्य विषयप्रीतेः क्षणिकायाः इन्द्रियाणि निवर्तयेत् आत्मनि अक्षय सुखार्थी इति अर्थः। इतः च निवर्तयेत् ये हि संस्पर्शजा भोगा दुःखयोनय एव ते आद्यन्तवन्तः कौन्तेय न तेषु रमते बुधः। ये हि यस्मात् संस्पर्शजाः
विषयेन्द्रिय संस्पर्शेभ्यो जाताः भोगा भुक्तयः दुःखयोनय एव ते अविद्याकृतत्वात्। दृश्यन्ते हि आध्यात्मिकादीनि दुःखानि तन्निमित्तानि एव। यथा इहलोके तथा परलोके अपि इति गम्यते एव शब्दात्। न संसारे सुखस्य गन्धमात्रम् अपि अस्ति इति बुद्ध्वा विषयमृगतृष्णिकाया इन्द्रियाणि निवर्तयेत्। न केवलं दुःखयोनय एव आद्यन्तवन्तश्च आदिः विषयेन्द्रियसंयोगो भोगानाम् अन्तश्च तद्वियोग एव। अतः आद्यन्तवन्तः अनित्याः मध्यक्षणभाविकत्वात् इत्यर्थः। कौन्तेय न तेषु भोगेषु रमते बुधः विवेकी अवगत परमार्थतत्त्वः। अत्यन्तमूढानाम् एव हि विषयेषु रतिः दृश्यते यथा पशुप्रभृतीनाम् भावित्वात् इत्यर्थः। कौन्तेय न तेषु भोगेषु रमते बुधः विवेकी अवगत परमार्थतत्त्वः। अत्यन्तमूढानाम् एव हि विषयेषु रतिः दृश्यते यथा पशुप्रभृतीनाम्। अयं च श्रेयो मार्ग प्रतिपक्षी कष्टतमो दोषः सर्वान् अर्थप्राप्तिहेतुः दुर्निर्वारश्च इति तत्परिहारे यत्र आधिक्यं कर्तव्यम् इत्याह भगवान्। शक्नोति हैव यः प्रसोढुं प्राक्शरीरविमोक्षणात् कामक्रोधोद्भवं वेगं स युक्तः स सुखी नरः। शक्नोति उत्सहते इह एव जीवन एव यः सोढुं प्रसहितुं प्राक् पूर्वं शरीर विमोक्षणात् मरणात् इति अर्थः। मरण सीमाकरणं जीवतः अवश्यं भाविः कामक्रोधोद्भवो वेगः। अनंत निमित्तवान् हि सः इति यावत् मरणं तावत् न विस्रम्भणीय इत्यर्थः। कामः इंद्रियगोचर प्राप्ते इष्टे विषये श्रूयमाणे स्मर्यमाणे वा अनुभूते सुखहेतौ या गर्धिः तृष्णा स कामः। क्रोधश्च आत्मनः प्रतिकूलेषु दुःखहेतुषु दृश्यमानेषु श्रूयमाणेषु स्मर्यमाणेषु वा यो द्वेषः सः क्रोधः। तौ कामक्रोधौ उद्भवो यस्य वेगस्य सः कामक्रोधोद्भवः वेगः। रोमाञ्चन प्ररुष्टनेत्रवदनादिलिङ्गः अंतःकरण प्रक्षोभरूपः कामोद्भवो वेगः। गात्र प्रकंपन प्रस्वेद संदष्टोष्ठ पुटरक्तनेत्रादिलिङ्गः क्रोधोद्भवो वेगः। तं कामक्रोधोद्भवं वेगं यः उत्सहते प्रसहते सोढुं प्रसहितुं सः युक्तः योगी सुखी च इहलोके नरः। कथं भूतश्च ब्रह्मणि स्थितः ब्रह्म प्राप्नोति इति आह भगवान्। योऽन्तः सुखोऽन्तरारामः तथान्तर्ज्योतिरेव यः स योगी ब्रह्मनिर्वाणं ब्रह्मभूतो विगच्छति। यः अन्तः सुखः अन्तः आत्मनि सुखं यस्य सः अन्तः सुखः। तथा अंतरेव आत्मनि आरामः आरमणं क्रीडा यस्य सः अंतरारामः। तथा एव अन्तः एव आत्मनि एव ज्योतिः प्रकाशो यस्य सः अंतर्ज्योतिरेव। यः ईदृशः सः योगी ब्रह्मनिर्वाणं ब्रह्मणि निर्वृत्तिं मोक्षम् इह जीवन एव ब्रह्मभूतः सन् अधिगच्छति प्राप्नोति। किंच लभन्ते ब्रह्मनिर्वाणं ऋषयः क्षीणकल्मषाः छिन्नद्वैधा यतात्मानः सर्वभूतहिते रताः।
लभन्ते ब्रह्मनिर्वाणं मोक्षं ऋषयः सम्यग्दर्शिनः सन्न्यासिनः क्षीणकल्मषाः क्षीणपापाः निर्दोषाः छिन्नद्वैधाः छिन्नसंशयाः यतात्मानः संयतेन्द्रियाः सर्वभूतहिते रताः सर्वेषां भूतानां हिते आनुकूल्ये रताः अहिंसका इति अर्थः। किंच कामक्रोधवियुक्तानां यतीनां यतचेतसाम् अभितो ब्रह्मनिर्वाणं वर्तते विदितात्मनाम्। कामक्रोधवियुक्तानां कामश्च क्रोधश्च कामक्रोधौ ताभ्यां वियुक्तानां यतीनां सन्न्यासिनां यतचेतसां संयत अंतःकरणानां अभितः उभयतः जीवतां मृतानां च ब्रह्मनिर्वाणं मोक्षो वर्तते विदितात्मनां। विदितः ज्ञातः आत्मा येषां ते विदितात्मानः तेषां विदितात्मनां सम्यक् दर्शनाम् इत्यर्थः। सम्यक् दर्शन निष्ठानां सन्न्यासिनां सद्यः मुक्तिः उक्ता। कर्मयोगश्च ईश्वरार्पित सर्वभावेन ईश्वरे ब्रह्मणि आधाय क्रियमाणः सत्त्वशुद्धि ज्ञानप्राप्ति सर्वकर्म संन्यासक्रमेण मोक्षाय इति भगवान् पदे पदे अब्रवीत् वक्षति च। अथ इदानीं ध्यानयोगं सम्यक् दर्शनस्य अन्तरङ्गं विस्तरेण वक्ष्यामि इति तस्य सूत्रस्थानीयान् श्लोकान् उपदिशति स्म। स्पर्शान् कृत्वा बहिर्बाह्यांश्चक्षुश्चैवान्तरे भ्रुवोः प्राणापानौ समौ कृत्वा नासाभ्यन्तरचारिणौ यतेन्द्रियमनो बुद्धि मुनिर्मोक्षपरायणः विगतेच्छा भयक्रोधो यः सदा मुक्त एव सः। स्पर्शान् शब्दादीन् कृत्वा बहिः बाह्यान् श्रोत्राद्रिद्वारेण अन्तः बुद्धौ प्रवेशिताः शब्दादयः विषयाः तान् अचिन्तयतः शब्दादयो बाह्या बहिरेव कृताः भवन्ति तान् एवं बहिः कृत्वा चक्षुश्चैव अन्तरे भ्रुवोः कृत्वा इति अनुसृज्यते। तथा प्राणापानौ नासाभ्यन्तरचारिणौ समौ कृत्वा यतेन्द्रियमनो बुद्धिः यतानि संयतानि इन्द्रियाणि मनः बुद्धिश्च यस्य सः यतेन्द्रियमनो बुद्धिः। मननात् मुनिः सन्न्यासी मोक्षपरायणः एवं देहसंस्थानात् मोक्षपरायणः मोक्ष एव परम् अयनं परागतिः यस्य सः अयं मोक्षपरायणो मुनिः भवेत्। विगतेच्छा भयक्रोधः इच्छा च भयं च क्रोधश्च इच्छा भयक्रोधाः ते विगताः यस्मात् सः विगतेच्छा भयक्रोधः। यः एवं वर्तते सदा सन्न्यासी मुक्त एव सः न तस्य मोक्षाय अन्यः कर्तव्यः अस्ति। एवं समाहितचित्तेन किं विज्ञेयम् इति उच्यते। भोक्तारं यज्ञतपसां लोक सर्वलोकमहेश्वरं सुहृदं सर्वभूतानां ज्ञात्वा मां शान्तिमृच्छति इति श्री महाभारते शतसहस्र्यां संहितायां वैयासिक्यां भीष्मपर्वणि श्रीमद्भगवद्गीतासूपनिषत्सु ब्रह्मविद्यायां योगशास्त्रे श्रीकृष्णार्जुनसंवादे सन्न्यासयोगो नाम पंचमोऽध्यायः। भोक्तारं यज्ञतपसां यज्ञानां तपसां च कर्तृरूपेण देवतारूपेण च सर्वलोकमहेश्वरं सर्वेषां लोकानां महान्तम् ईश्वरं सुहृदं सर्वभूतानां सर्वप्राणिनां प्रत्युपकारनिरपेक्षतया उपकारिणं सर्वभूतानां हृदयेशयं सर्वकर्मफलाध्यक्षं सर्वप्रत्ययसाक्षिणं मां नारायणं ज्ञात्वा शान्तिं सर्वसंसार उपरतिं रुच्छति प्राप्नोति इति श्रीमत्परमहंस परिव्राजकाचार्यस्य श्री गोविंद भगवत
पूज्यपादशिष्यस्य श्रीमच्छङ्करभगवतः कृतौ श्रीमद्भगवद्गीताभाष्ये पञ्चमोऽध्यायः।